गणेशाष्टकम् गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनीचक्रचारम् भवभयपरिहार दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिनाहस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशम् भज भवगिरिनाशमालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसम् विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कण्ठदेशे विचित्रम् दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम् दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दम् दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्ददन्दम् त्रिनयनयुतबाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानाञ्चजाले धवलकुसुममाले यस्य शीर्ष्णसताले गणपतिमभिवन्दे सर्वदा चक्रपाणिम् वपुषि महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणम् गजमितदलपद्मं संस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदशस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तस्वस्थम् शबलकुटीरशुण्डं चैकतुण्डं वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डम् कल्पद्रुमाढस्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्तरूपं यः पूजयत्तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवन्नो नृणां पठतां दुःखनाशाय विद्यां संश्रियामश्नुते गणेशाष्टकम् गणेशाष्टकम् इति श्रीपद्मपुराणे उत्तरखण्डे व्यासविरचितं गणेशाष्टकं सम्पूर्णम्।